अस्मिलत। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पहलगाम स्थले जातम् आतङ्क्याक्रमणम् आलक्ष्य प्रधानमन्त्री मोदी स्वीयां सौदी अरब यात्रां मध्ये एव त्यक्त्वा स्वदेशं प्रत्यावर्तयति। मन्त्रिमण्डल सुरक्षा समितेः मन्त्रणां कर्तुम् असौ शक्नोति। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः ट्रम्प इत्येषः प्रधानमन्त्रिणा मोदिना समं दूरभाषं समाचर्य आतङ्क्याक्रमणे मृतान् प्रति प्रकटितवान् संवेदनाम्। उक्तवान् आतङ्कवादस्य विरोधे संघर्षे संयुक्तराज्यामेरिकादेशः भारतेन समं सुदृढं तिष्ठति। मुस्लिम वर्ल्ड लीग इत्येतं समेत्य जगतः अनेके नेतारः संघटनानि च आक्रमणं निन्दितवन्तः। गृहमन्त्री अमित शाहः अद्य आतङ्क्याक्रमणस्थलस्य निरीक्षणं कुर्यात्। गतदिने श्रीनगरे गृहमन्त्री आक्रमणप्रकरणे उच्चस्तरीयं सुरक्षोपवेशनं समाचरितवान् आसीत्। सः उक्तवान् यत् आक्रमणे संलिप्ताः कथमपि नैव त्यक्ष्यन्ते। अन्ते तावत् पहलगाम स्थले संजाते आतङ्क्याक्रमणे 16 जनाः मृताः। विदेशी नागरिकद्वयम् अपि मृत्युमुपगतम्। लश्कर तैयबा संघटनेन सम्बद्धः TRF इति समूहः आक्रमणस्य उत्तरदायित्वं स्वीकृतवान्। आक्रमणस्य अन्वीक्षणं करिष्यति तावत् राष्ट्रियान्वेषणाभिकरणम्। पहलगाम स्थले जातस्य आतङ्कवाद्याक्रमणस्य विरोधे अद्य जम्मू कश्मीर पिधान आह्वानं। राजनीतिक सामाजिक संघटनैः उच्चन्यायालयेन अभिकरणैः अथ अन्य संस्थाभिः समर्थितं जम्मू कश्मीर पिधानम्। अनेकाः प्रशासनेतर संस्थाः तत्र अवकाशं घोषितवत्यः। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी पहलगाम स्थले जातम् आतङ्क्याक्रमणम् आलक्ष्य सौदी अरब यात्रां मध्ये एव त्यक्त्वा स्वदेशं प्रत्यावर्तयति। आधिकारिकसूत्रानुसारम् अद्य मन्त्रिमण्डलेन सुरक्षाप्रकरणे विचारार्थं मन्त्रणा समाकारिता अस्ति। एतस्मिन् उपवेशने प्रधानमन्त्री नरेन्द्र मोदी सहभागितां समाचरेत्। अवधेयं यत् प्रधानमन्त्री नरेन्द्र मोदी द्विदिनात्मिकीं यात्रामुद्दिश्य गतदिने सौदी अरब देशं प्राप्तवान्। परं तत्र पहलगाम आतङ्क्याक्रमणं निध्याय रात्रिभोजे अपि नैव सम्मिलितवान् अथ स्वदेशं प्रत्यावर्तितवान्। इतः पूर्वं गतदिने जातं पहलगाम आतङ्क्याक्रमणम् आलक्ष्य प्रधानमन्त्री मोदी दुःखं प्रकटितवान्। असौ उक्तवान् यत् आक्रमणे संलिप्ताः कथमपि नैव त्यक्ष्यन्ते। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी पहलगाम आतङ्क्याक्रमणे गृहमन्त्रिणा अमित शाहेन समं दूरभाषं कृत्वा घटनास्थलस्य निरीक्षणार्थम् उक्तवान्। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रधानमन्त्रिणा नरेन्द्र मोदिना समं दूरभाषं कृतवान्। अथ जम्मू कश्मीरे जाते आतङ्क्याक्रमणे निर्दोषजनानां मृत्युमालक्ष्य स्वीयां संवेदनां व्यक्तवान्। राष्ट्रपतिः ट्रम्प इत्येषः आतङ्क्याक्रमणं निन्दितवान् अथ आक्रमणे संलिप्तेभ्यः कठोरदण्डप्रदानाय भारतस्य समर्थनं समाश्वासितवान्। सममेव संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः उक्तवान् यत् भारतं संयुक्तराज्यामेरिकादेशः च आतङ्कवादविरोधे जायमाने संघर्षे सहैव स्तः। तावत् प्रधानमन्त्री मोदी राष्ट्रपतेः ट्रम्प इत्येतस्य समर्थनाय तस्मै धन्यवादं प्रदत्तवान् अथ उक्तवान् यत् भारतम् आतङ्कवाद्याक्रमणस्य अपराधिनः दण्डयितुम् अथ पीडितेभ्यः न्याय प्रदातुं दृढसङ्कल्पम् अस्ति। जम्मू कश्मीरस्य पहलगाम स्थले दुरापादितस्य दुर्दान्तातङ्क्याक्रमणस्य चतुर्षु दिक्षु निन्दा क्रियमाणा अस्ति। मुस्लिम वर्ल्ड लीग इत्येतस्य महासचिवः शेख मोहम्मद बिन अब्दुल करीम अल इसा ह्यः जेद्दा नगरे प्रधानमन्त्रिणं मोदिनं मिलितवान्।
असौ जम्मूकश्मीरे आचरितं भयावहम् आतङ्क्याक्रमणं कठोरतया निन्दितवान्। आतङ्क्याक्रमणे मृतकेभ्यः निर्दोषजनेभ्यः च स्वीयाः संवेदनाः प्रकटितवान्। तत्रैव इस्रायेल् देशीयः प्रधानमन्त्री बेञ्जामिन् नेतन्याहू इत्येषः पहलगाम आतङ्क्याक्रमणं भृशं निन्दितवान्। असौ व्रणितेभ्यः मृतकेभ्यः च स्वीयाः संवेदनाः प्राकाटयत्। उक्तवान् यत् आतङ्कवादं विरुध्य सञ्जाते संघर्षे इस्रायेल् देशः भारतेन सह अस्ति। एतद् देशीयः विदेशमन्त्री गिदोन् सार् इत्यसौ अपि एतस्मिन् आतङ्क्याक्रमणं विरुध्य दुःखं प्रकटितवान्। इटली देशीया प्रधानमन्त्रिपदासीना जियोर्जिया मेलोनी इत्येषा अपि पहलगाम आतङ्क्याक्रमणं निध्याय दुःखं प्रकाशितवती। सा उक्तवती यत् अनेन आतङ्क्याक्रमणेन सा दुःखिता अस्ति। प्रभावितेभ्यः जनेभ्यः भारतीयजनेभ्यश्च इटली देशः स्वीयाः संवेदनाः प्रकटयति। तावत् जर्मन् देशीयः राष्ट्रप्रमुखः ओलाफ् शोल्ज़ इत्यसौ पहलगाम स्थले सञ्जातम् आतङ्क्याक्रमणं भृशं निन्दयत्। असौ उक्तवान् यत् पीडितानां शीघ्र स्वास्थ्यलाभाय प्रार्थयामः। जर्मनी देशः भारतीयजनेभ्यः संवेदनाः प्रकटयति। पहलगाम आतङ्क्याक्रमणं निन्दयन् कथितवान् यत् अन्ताराष्ट्रियविधीनाम् उल्लङ्घनं कृत्वा सुरक्षां स्थिरतां च निर्बलीकर्तुं हिंसाम् आतङ्कवादं सर्वतोदृशा स्थायीरूपेण निराक्रियते। सममेव ईरान् देशः अपि आतङ्किघटनाम् इमाम् आलक्ष्य निन्दां प्रकाशितवान्। सामाजिकसञ्चारपटले च अस्यां घटनायां महत् दुःखं प्राकाटयत्। समेषां व्रणितानां शीघ्रस्वास्थ्यलाभाय काङ्क्षयत्। अपरतः भारतयात्रारतः संयुक्तराज्यामेरिकादेशीयः उपराष्ट्रपतिः JD वेन्स् इत्यसौ अपि आतङ्क्याक्रमणम् इदं भृशं निन्दयत्। असौ मृतकेभ्यः स्वीयाः संवेदनाः प्रकटयन् उक्तवान् यत् अस्मिन् भयावहे आक्रमणे अस्मदीयाः विचाराः प्रार्थनाः च पीडितैः सह सन्ति। तावत् रूस् देशीयः राष्ट्रपतिः व्लादिमिर् पुतिन् इत्यसौ अपि राष्ट्रपतये द्रौपदी मुर्मू वर्यायै अथ च प्रधानमन्त्रिणे मोदिने सम्प्रेषिते स्वीये सन्देशे पहलगाम स्थले दुरापादिते नृशंसम् आतङ्कवाद्याक्रमणं नैकेषां पर्यटकानां हत्याप्रकरणे महत् दुःखं प्रकटितवान्। असौ क्रूरापराधं प्रत्याख्यापितवान्। असौ षड्यन्त्रकारिभ्यः प्रति कठोरतया व्यवहर्तुं काङ्क्षयत्। गृहमन्त्री अमितशाहः जम्मूकश्मीरस्य पहलगाम स्थले पर्यटकान् लक्ष्यीकृत्य जातस्य आतङ्क्याक्रमणस्य अनन्तरं श्रीनगरे वरिष्ठाधिकारिभिः समम् उच्चस्तरीयं समीक्षोपवेशनं कृतवान्। एतस्मिन् उपवेशने जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा इत्येषः, जम्मूकश्मीरस्य मुख्यमन्त्री उमर अब्दुल्ला इत्येषः, केन्द्रीय गृहसचिवः गोविन्द मोहनः अथ गुप्तचराभिकरणस्य निदेशकः, सेनानिदेशकः, मन्त्रालयानां विभिन्नाभिकरणानाम् अधिकारिणः च उपवेशने सहभागितां कृतवन्तः। सूत्रानुसारम् उपवेशने उमर अब्दुल्ला इत्येषः आक्रमणविषयम् उपस्थापितवान्। तावत् गृहमन्त्री अद्य उपराज्यपालेन मनोज सिन्हा इत्यनेन समं पहलगाम स्थले घटनास्थलम् उपेत्य आतङ्क्याक्रमणस्य प्रत्यक्षदर्शिभिः समं संवादं करिष्यति इति सूच्यते। सूचनानुसारं गृहमन्त्री उपचर्यमाणान् व्रणितान् द्रष्टुं चिकित्सालयमपि गच्छेत्। ध्येयं यत् गृहमन्त्री गतरात्रौ श्रीनगरस्य राजभवनं प्राप्तवान् आसीत्। ह्यः सायङ्काले जम्मूकश्मीरे अत्यन्तं दुःखावहं वृत्तं दृष्टिपथे समागतम्। पहलगाम क्षेत्रे दुर्दान्त आतङ्किनः पर्यटकान् आलक्ष्य कायरतापूर्णं गोलिकावर्षणं कृतवन्तः, यस्मिन् नैके जनाः मृत्युमुपगताः सूच्यन्ते। तावत् जम्मूकश्मीरस्य पहलगाम स्थले गतदिने जाते आतङ्कवाद्याक्रमणे पर्यटकानां मृत्योः अनन्तरं कश्मीरोपत्यकायां भूयोऽपि सुरक्षा समेधितं गता। आक्रमणं श्रीनगरात् प्रायः 85 किलोमीटर् मितं दूरं दक्षिणकश्मीरस्य अनन्तनाग जनपदे सञ्जातम्। तत्र क्षेत्रे नियुक्तेन सकलसेनाद्वारा संयुक्तम् अन्वेषणाभियानं सञ्चाल्यमानम् अस्ति। आक्रमणे संलिप्तानाम् अन्वेषणार्थं विशेषबलानि नियोजितानि सन्ति। तावत् राजमार्गेषु संवेदनशीलक्षेत्रेषु च अतिरिक्तारक्षिस्थात्राणि स्थापितानि सन्ति।
प्रमुखप्रतिष्ठानेषु पर्यटनस्थलेषु च त्वरितप्रतीकारबलं च स्थापितम् अस्ति। तत्रैव जम्मूकश्मीरे प्रशासनं श्रीनगरे अनन्तनागे च पर्यटकेभ्यः अहोरात्रं प्रवर्तमाना साहाय्यसेवा स्थापितवती। अनन्तनाग आरक्षिबलम् अपि एकां साहाय्यसङ्ख्यां प्रकाशितवत्। आरक्षिबलं पर्यटकेभ्यः अहोरात्रं प्रवर्तमानां वाट्सएप साहाय्यसेवामपि प्रकाशितवत्। पहलगाम स्थले जातस्य आतंकवाद्याक्रमणस्य विरोधे अद्य जम्मूकश्मीर पिधानाह्वानं तत्र राजनीतिक-सामाजिक-संघटनैः उच्चन्यायालयेन अभिकरणैः अथ अन्यसंस्थाभिः अपि समर्थितम् अस्ति। जम्मूकश्मीर पिधाने तत्र अनेकाः प्रशासनेतरसंस्थाः तत्र अवकाशं घोषितवत्यः। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।